अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 43 सर्गः। ततः स किङ्करान् हत्वा हनूमान् स्थानमास्थितः। वनं भग्नं मया चैत्य प्रासादो न विनाशितः। तस्मात् प्रासादमप्येवं भीमं विध्वंसयाम्यहम् इति सञ्चिन्त्य मनसा हनूमान् दर्शयन् बलम् चैत्यप्रासादमाप्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह हरिश्रेष्ठो हनूमान् मारुतात्मजः। आरुह्य गिरिसङ्काशं प्रसादं हरियूथपः बभौ स सुमहातेजा प्रतिसूर्य इवोदितः। सम्प्रदृष्ट्य च दुर्दर्शं चैत्यप्रासादमुत्तमम् हनूमान् प्रज्वलन् लक्ष्म्या पारियात्रोपमोऽभवत्। स भूत्वा सुमहाकाय प्रभावान् मारुतात्मजः दृष्टमास्फोटयामास लङ्कां शब्देन पुरायन्। तस्या स्फोटितशब्देन महता श्रोत्रघातिना पेतुर्विहाङ्गमास्तस्त्रा चैत्यपालाच्च मोहिताः। अस्त्रविजयितां रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालिताः। दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः। हनूमाच्चित्रुसैन्यानां निहन्ता मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। अर्दयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धार्दो गमिष्यामि मिषतां सर्वरक्षसाम्। एवमुक्त्वा विमानस्तश्चैत्यस्तान् हरियूथपः ननाद भीमनिर्ह्रदो रक्षसां जनयन् भयम्। तेन शब्देन महता चैत्यपालास्यतं ययुः गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परस्वधान् विसृजन्तो महाकाया मारुतिं पर्यवारयन्। ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः अजुघ्न् वानरश्रेष्ठं बाणैश्चाधिच्च सन्निवैः आवर्त इव गङ्गायास्तोयस्य विपुलो महान्। परिक्षिप्य हरिश्रेष्ठं स बभौ रक्षसां गणः। ततो वातात्मजः क्रुद्धो भीमरूपं समास्थितः प्रासादस्य महान्तस्य स्तम्भं हेम परिष्कृतम् उत्पपाटयित्वा वेगेन हनूमान् पवनात्मजः। ततस्तं भ्रामयामास शतधारं महाबलः। तत्र चाग्निः समभवत् प्रासादाच्चप्यदह्यत। दह्यमानं ततो दृष्ट्वा प्रासादं हरियूथपः स राक्षसशतं हत्वा वज्रेणीन्द्रैवासुरान्। अन्तरिक्षे स्थितः श्रीमान् इदं वचनमब्रवीत् मादृशानां सहस्राणि विसृष्टानि महात्मनां बलीनां वानरेन्द्राणां सुग्रीववसवर्तिनाम् अटन्ति वसुधां कृष्णां वयमन्ये च वानराः। दशनागबला केचित् दशगणोत्तराः केचिन्नागसहस्रस्य बभूवुस्तुल्य विक्रमाः। सन्ति चौघबला केचिद्वयबलोपमा अप्रमेय बलाचान्ये तत्रासन् हरियूथपाः। ईदृग्विधैस्तु हरिभुर्वृतो दनन्तकायुधैः शतैशतसहस्रैश्च कोटिभिर्युतैरपि आगम्य सुग्रीवः सर्वेषां वो निषूदनाः। नेयमस्ति पुरी लङ्का न यायं न च रावणः
यस्मादिक्ष्वाकुनाथेन बद्धं वैरं महात्मना। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 43 सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 44 सर्गः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्ट्रो निर्जगामदनुर्धरः रक्तमाल्याम्बरधरस्रग्वी रुचिरकुण्डलः महान् विवृत्तनयनश्चण्डः समरदुर्जयः धनुश्चक्रधनुप्रख्यं महाद्रुचिरसायकं विस्पारयानो वेगेन वज्रासनिसमस्वनं तस्य विस्पारघोषेण धनुषो महता दिशः प्रदिशच्च नभश्चैव सहसा समपूर्यत रथेन करयुक्तेन तमागतमुदीक्षसः हनुमान् वेगसम्पन्नो जहर्ष च ननाद च तं तोरणविटङ्कस्तं हनुमन्तं महाकपिं जम्बुमाली महाबाहुर्विव्याधनिशतैः शरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाहुर्विव्याधनाराचैर्दशभिस्तं कपीश्वरम् तस्य तच्चुषुभे ताम्रं शरणे विहतं मुखं शरधीवाम्बुजं पुल्लं विद्धं भास्कररश्मिना ततश्च रक्तं रक्तेन रञ्जितं शुशुभे मुखं यथाकाशे महापद्मं सिक्तं चन्दनबिन्दुभिः चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेत्ति विपुलां ददर्श महतीं शिलां तरसा तां समुत्पाट्य चिक्षेप बलवद्बली तां शरैर्दशभिक्रुद्धस्ताडयामास राक्षसः विपन्नं कर्म तद्दृष्ट्वा हनुमान् चण्डविक्रमः सालं चतुर्भिश्चिच्छेदवानरं पञ्चभिर्भुजे उरस्येकेन बाणेन दशभिस्तुस्तनान्तरे सशरैः पूरिततरक्रोधेन महता वृतः तमेव परिगं गृह्य भ्रामयामास वेगतः अतिभोगेति वेगेन भ्रामयित्वा बलोत्कटः परिगं पातयामास जम्बूमालिर्महोरसि तस्य चैव शिरो नास्ति न बाहु न च जानुनी न धनुर्न रथो नाश्वासास्तत्रा दृश्यन्त नेशवः सहातास्तरासा तेन जम्बुमाली महाबलः पपात निहतो भूमौ चूर्णिताङ्गविभूषणः जम्बुमालिञ्च निहतं किङ्कराञ्च महाबलान् चुक्रोधरावणः श्रुत्वा कोपसंरक्तलोचनः सरोषसंवर्तिता ताम्रलोचन प्रहस्तपुत्रे निहते महाबले आमात्य पुत्रानतिवीर्यविक्रमान् समाधिदेशासु निशाचरेश्वरः। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 44 सर्गः।